ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानगुणान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीदुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीरुहस्य बीजाय चूडामणिकृतविधुर्बलयीकृतवासुकी भवो भवतु भव्याय लीलाताण्डवपण्डितः। लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधौ विधुमव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषमतं मितेन वचसा सिद्धान्तमुक्तावलीगूढार्थांस्तनुते यथामति महादेवः परेषां मुदे। तर्हि तत्पुरुषपर्यन्तं समाप्तं पूर्वम्। इदानीम् अव्ययीभावसमासः। अव्ययीभावसमासस्थले अश्वपदविग्रहः इति किञ्चित् भवति। अश्वपदविग्रहः नाम किम् इत्युक्तौ समस्यमान नाम समासे यानि पदानि विद्यन्ते तदतिरिक्त पदानां यदि विग्रहवाक्ये निवेशः तर्हि अश्वपदविग्रहः इति उच्यते। उपकुम्भम् इत्यस्ति, कुम्भस्य समीपम् इति तस्य विग्रहवाक्यं। तर्हि उपकुम्भम् इति समासे उप इति कुम्भं कुम्भ अम् इति पदानि सन्ति अथवा पदानि सन्ति इति अथवा उपकुम्भ इति वा स्वीकरोतु पदे स्तः। तदपेक्षया अतिरिक्तं पदं समीपम् इति पदं। तर्हि तत्पदं प्रकृते किं समासघटकतया तत्र उपयुज्यते इति कृत्वा विग्रहवाक्यान्तर्गतत्वेन उपयुज्यते इत्यतः अश्वपदविग्रहः इत्युच्यते। तदुच्यते उपकुम्भम् अर्धविप्पली इत्यादौ परपदे तत्सम्बन्धिनि लक्षणा पूर्वपदं पूर्वपदार्थप्रधानतया च अन्वयबोधः। परपदे तत्सम्बन्धिनि लक्षणा नाम कुम्भसम्बन्धिनि लक्षणा, उपपदार्थः समीपम् इति तत्र अभेदसम्बन्धेन अन्वयः, पूर्वपदार्थप्रधानतया च शाब्दबोध अन्वयबोधः। नाम उपकुम्भम् इत्यत्र उप इति उपसर्गस्य तावत् समीपम् इत्यर्थः। कुम्भशब्दस्य कुम्भसम्बन्धिनि लक्षणा, कुम्भः एव अर्थः किन्तु कुम्भसम्बन्धिनि लक्षणा। कुम्भसम्बन्धिनः पदार्थस्य अभेदसम्बन्धेन समीपपदार्थे अन्वयः। तर्हि अन्वयबोधस्तु कथं भवति इत्युक्तौ कुम्भसम्बन्ध्यभिन्न समीपम् इति कुम्भसमीपवर्ती इत्यर्थः भवति अन्ततो गत्वा। अत्र इदं किञ्चित् विलक्षणं भवति। अत्र कुम्भस्य समीपम् इति अश्वपदविग्रहः। अश्वपदविग्रहः नाम किम् इत्युक्तौ अथः उच्यते समस्यमानपदमात्रघटितविग्रहकसमासस्य स्वपदविग्रहस्य समासस्य तादृशविग्रहवाक्यं स्वपदविग्रहवाक्यम् इत्युच्यते। समस्यमान पदमात्र घटित विग्रहकः समासः। राजपुरुषः इत्यत्र राज्ञः पुरुषः इति। तर्हि समस्यमानं यत् पदं समस्यमानानि यानि पदानि अथवा पदे वा पदानि वा तादृशपदमात्र घटितं यद् विग्रहवाक्यं, तादृशविग्रहवाक्यकम् अथवा तादृशपदघटितः यः विग्रहः, तादृशविग्रहकः यः समासः सः स्वपदविग्रहवाक्यम्। सः स्वपदविग्रहवाक्यम् इति उच्यते। समासस्य स्वपदविग्रहवाक्यकस्य विग्रहस्य समासस्य तादृशं यद्विग्रहवाक्यं नाम समस्यमान पदघटितं यद्विग्रहवाक्यं तत् स्वपदविग्रहवाक्यम् इत्युच्यते। तद्भिन्नम् अस्वपदविग्रहवाक्यम् इति भवति। स एव नित्यसमासः तद्भवति। इदं सर्वं मास्तु इदानीं पूर्वपदार्थप्रधानतया। पूर्वपदार्थः नाम कः? समीपम् इत्यर्थः। उपशब्दस्य समीपम् इत्यर्थः। तर्हि तत्प्रधानतया नाम तद्विशेष्यकः तत्र अन्वयबोधो भवति। यथा कुम्भपदलक्षितस्य कुम्भसम्बन्धिनः उपपदार्थसमीपे अभेदान्वयात् कुम्भसम्बन्ध्यभिन्नसमीपम् इत्युपपदार्थविशेष्यकः अन्वयबोधः इत्यर्थः। एवं रीत्या अत्र अर्थबोधः भवति। केचित्तु उपपदार्थः सामीप्यं न तु समीपम्। तर्हि एते किं वदन्ति? उपपदार्थस्य सामीप्यम् इत्यर्थः न तु समीपम्। सामीप्यं समीपम् इत्यनयोः कः भेदः? सामीप्यविशिष्टः समीपः। यथा
नील किं नीलत्वं नीलः, नीलत्वं नाम नीलरूपं, नीलः नाम नीलरूपविशिष्टः, तद्वत् सामीप्यविशिष्टः समीपः। तर्हि एते किं वदन्ति? उपपदार्थः सामीप्यं न तु समीपं, समीपे उपपद लक्षणास्वीकारे तु पदद्वय लक्षणापेक्षया। तर्हि एते किं वदन्ति? तर्हि सामीप्यमित्येव अर्थः, न तु समीपं। तर्हि किन्तु पूर्वोक्तरीत्या पूर्वं किमुक्तं? कुम्भशब्दस्य कुम्भसम्बन्धिने लक्षणा, तस्य उपपदार्थे समीपे अन्वयः इति तत्र क्लेशः नास्ति। तर्हि किमस्ति तत्र? समस्यमानपदयोः एकस्यैव पदस्य लक्षणा। किं? कुम्भशब्दस्य कुम्भसम्बन्धिनि लक्षणा, उपपदस्य तावत् लक्षणा नास्ति इत्यासीत्। इदानीम् एतेषाम् अभिप्रायः किं भवति? उपशब्दस्य सामीप्यमेव अर्थः, न तु समीपम्। तर्हि कुम्भशब्दस्य तु लक्षणा स्वीकार्या इति पूर्वमुक्तं, कुम्भसम्बन्धिनि। तर्हि कुम्भसम्बन्धिनि लक्षणा स्वीक्रियते चेत् तस्य अन्वयः सामीप्ये न भवति, किन्तु समीपे एव भवति। सामीप्ये न भवति, सामीप्य विशिष्टे एव भवति। तर्हि किं कर्तव्यं? पुनः उपशब्दस्यापि सामीप्य विशिष्टे लक्षणा स्वीकार्या भवेत्। तर्हि सामीप्य विशिष्टे लक्षणा चेत् किं भवति? कुम्भशब्दस्य कुम्भसम्बन्धिनि लक्षणा, उपशब्दस्य सामीप्य विशिष्टे लक्षणा इति पदद्वयं बहुधा कड् भवति। पुनः वदामि वा? एवं। तर्हि किं भवति? इदानीम् एते किं वदन्ति? उपशब्दस्य सामीप्यमित्येव अर्थः, कुम्भशब्दस्य तावत् कुम्भसम्बन्धिनि लक्षणा इत्युक्तं। कुम्भसम्बन्धिनि लक्षणा चेत् सामीप्ये कुम्भसम्बन्धिनः पदार्थस्य अभेदेन अन्वयः न सम्भवति। अभेदेन अन्वयः न सम्भवति। तदर्थं किं कर्तव्यम् इत्युक्तौ सामीप्य विशिष्टे उपशब्दस्यापि लक्षणा इति स्वीकार्य, तदा एव कुम्भसम्बन्ध्यभिन्नः समीपः अथवा समीपः पदार्थः इति अन्वयबोधो भवति। किमर्थम् एवं कल्तव्यम् इत्युक्तौ निपातातिरिक्तनामार्थयोः साक्षात् अभेद किम् अभेदसम्बन्धेन अन्वयः व्युत्पन्नः इति कश्चन नियमः पूर्वमुक्तः। अतः पदार्थानां मध्ये परस्परम् अभेदेन तावत् अन्वयः एव वक्तव्यः। तादृश अन्वयः तावत् उपशब्दस्यापि लक्षणा स्वीकारे एव सम्भवति। तर्हि किं भवति? उपशब्दस्यापि लक्षणा, कुम्भशब्दस्यापि लक्षणा इति लक्षणाद्वयं, पदद्वयस्यापि लक्षणा इति क्लेशः। अतः एते किं वदन्ति? कुम्भशब्दस्यैव कुम्भसमीपे लक्षणा, उपपदं तात्पर्यग्राहकम्। तर्हि किमस्ति? कुत्रापि एकस्मिन्नेव पदे लक्षणा, तेनैव शाब्दबोधः, उपपदं तात्पर्यग्राहकं भवितुमर्हति। अतः तत्र न कश्चित् क्लेशः इति एतत्। केचित् तु उपपदार्थः सामीप्यं न तु समीपं, समीपे उपपदलक्षणा स्वीकारे तु। यदि अन्वय उपपत्त्यर्थं कुम्भसम्बन्धिनः पदार्थस्य अन्वयोपपत्त्यर्थम् उपपदस्यापि यदि सामीप्य विशिष्टे लक्षणा इति स्वीक्रियते, तदा पदद्वयलक्षणा भवेत्। ततः तदपेक्षया कुम्भपदस्यैव कुम्भसमीपे लक्षणा, उपपदं तात्पर्यग्राहकं, कुम्भसमीपमिति च अन्वयबोधः इत्याहुः। अत्र इतोपि लाघवमस्ति। कुम्भसमीपमिति कुम्भपदादेव शाब्दबोधो भवति, इदानीम् अन्वयानुपपत्त्यादिकं किमपि नास्ति, क्लेशादिकं नास्ति, उपपदं तात्पर्यग्राहकम् इति सम्भवति। किन्तु अत्र आहुः इत्यनेन किञ्चित् अस्वारस्यम् उक्तम्। किं तदस्वारस्यम् इति चेत्, पूर्वं किमुक्तम्? उपपदस्य सामीप्यमर्थः न तु समीपम् इति उक्तम्। तत्र प्रमाणं किम् इति वक्तुं नैव शक्यते। किमर्थं? न केवला प्रकृतिः प्रयोक्तव्या, नापि प्रत्ययः इति किमपि अस्ति कश्चन नियमः। तद्वदेव उपसर्गाणां केवलानां क्वापि प्रयोगः नैव दृश्यते। उप इति प्रयोगः कुत्रापि नास्ति। अधि, सं, वि इति केवलम् उपसर्गाणाम्, उपसर्गाः इति नामेव अस्ति तेषाम्, अन्यैः सह तेषां प्रयोगः इत्येव वक्तव्यम्। तर्हि केवल उपसर्गाणां क्वापि प्रयोगः नास्ति इत्यतः निश्चेतुं न शक्यते उपशब्दस्य कः अर्थः, सामीप्यं वा समीपं वा इति। अतः केचिदित्यादिग्रन्थेन यदुक्तम् उपपदस्य सामीप्यमर्थः न तु समीपम् इति यदुक्तं तत् किञ्चित् तथा प्रामाणिकं न भाति।
अनन्तरम् इदं किम् अस्वपदविग्रहवाक्यमत्र अस्वपदविग्रहवाक्यकः समासः अस्वपदविग्रहवाक्यकः समासः यदि उपशब्दस्य अर्थः एव न स्यात् कोऽपि तर्हि आस्वपदविग्रहवाक्यस्य वर्णनं दुष्करं कुम्भसमीपे इति तत्र इदं विग्रहवाक्यं तावत् दुष्करं भवति अतः अत्र किञ्चित् तथा स्वारस्यं नास्ति तदपेक्षया पूर्वोक्तरीत्या कुम्भशब्दस्य कुम्भसम्बन्धिनलक्षणा उपपदं तावत् समीपार्थकः तत्र च एतस्य अभेदसम्बन्धेनान्वयः तद्विशेष्यकतया एव च शाब्दबोधो भवति इत्येव सुस्थम् इत्येतेषाम् अभिप्रायः इति दिनकरीकारैः आहुः इत्यनेन इदं सूचितं केचित् इत्यादि ग्रन्थेन उक्तं तथा स्वरसं नास्ति इति जातम् इदानीम् अत्र यद्यप्यर्धविप्पली इति तत्पुरुषे शक्तिनिराकरणं पुनरुक्तं पूर्वं तत्पुरुषे तन्निरासात् तथापि पूर्वम् उत्तरपदार्थप्रधानराजपुरुषादौ तन्निराकरणं पूर्वपदलक्षणया इह च पूर्वपदार्थप्रधाने अर्धविप्पली इत्यादि तत्पुरुषे उत्तरपदलक्षणया तन्निराकरणम् इति भेदात् अपौनरुक्त्यम् इति ध्येयम् नाम अयं वस्तुतः अयं ग्रन्थः किमर्थम् आरब्धः वाक्ये लक्षणा नास्ति शक्तिर्वा लक्षणा वा नास्ति अतः एव तदन्तर्गततया एव समासेषु कथं शक्तिः अथवा लक्षणा इति निरूपयितुं तर्हि राजपुरुषः इत्यत्र पूर्वं किम् उक्तं राजपुरुषः इति समासे न लक्षणः अपि तु पूर्वपदस्यैव राजसम्बन्धिने लक्षणा इति आरभ्य उक्तं तर्हि तत्पुरुषे पूर्वमेव किं पूर्वपदार्थ किम् उत्तरपदार्थप्रधान तत्पुरुषस्थले पूर्वपदस्य विभक्त्यन्तार्थविशिष्टे लक्षणा इत्युक्तं किन्तु अर्धपिप्पली इति द्वितीया तत्पुरुषः अस्ति पिप्पल्याः अर्धम् अर्धपिप्पली इति उच्यते अत्र कथमस्ति अर्धपिप्पली इत्यत्र पिप्पली शब्दस्यैव लक्षणा स्वीक्रियते तर्हि तद्वदेव प्रकृते उपकुम्भम् इत्यादि स्थलेषु अपि अस्ति खलु तर्हि तत्र उक्तमेव प्रकृतेपि उक्तमिव भाति इति आशंका कदाचित् स्यात् अतः उच्यते अत्र यद्यप्यर्धपिप्पली इति तत्पुरुषे शक्तिनिराकरणं पुनरुक्तं पूर्वं तत्पुरुषे तन्निरासात् नाम अर्धपिप्पली इत्यत्रापि शक्तिनिराकरणं नाम कः अभिप्रायः समासे शक्तिनिराकरणं समासे यत् शक्तिनिराकरणमस्ति तत् पूर्वम् उक्तमेव तदेव पुनः अत्रापि उच्यते खलु इति भाति पिप्पल्याः अर्धम् अर्धपिप्पली इति तत्पुरुषसमासः अनन्तरम् एकवारं द्रष्टव्यम् अविभावोऽपि स्यात् तर्हि तत्र पुनरुक्तमेव खलु पूर्वमुक्तस्यैव पुनः उच्चारणम् अस्ति प्रकृते शक्तिनिराकरणम् इति चेत् तथा न यद्यपि पूर्वमेव तन्निरस्तं समासे शक्तिर्नास्ति तत्पुरुषे शक्तिर्नास्ति इति तथापि पूर्वम् उत्तरपदार्थप्रधान राजपुरुषादौ उत्तरपदार्थप्रधानतया खलु पुरुषपदार्थप्रधानतया शाब्दबोधः भवति तत्र तन्निराकरणं पूर्वपदलक्षणया कृतं राजपुरुषः इत्यत्र उत्तरपदार्थप्रधानतया यत्र बोधः भवति तत्र पूर्वपदस्य लक्षणया समासे लक्षणा निराकृता अत्र तु पूर्वपदार्थप्रधाने अर्धपिप्पली इत्यादि तत्पुरुषे उत्तरपदलक्षणया तन्निराकरणं नाम इदमपि अव्ययीभावोऽपि तत्पुरुषे एव खलु अन्तर्भवति इत्यभिप्रायः पूर्वमपि तदेव उक्तं पुनरत्रापि तदेव उच्यते खलु इति चेत् तथा न पूर्वं तु उत्तरपदार्थप्रधानतया यत्र अपबोधो शाब्दबोधो भवति तत्र पूर्वपदस्य लक्षणा स्वीक्रियते इत्यतः समासे शक्तिर्निराकृता प्रकृते तावत् पूर्वपदार्थप्रधानतया खलु उपकुम्भम् अर्धपिप्पली इत्यादौ पूर्वपदार्थप्रधानतया यत्र शाब्दबोधः तत्र उत्तरपदस्य लक्षणा स्वीक्रियते
इत्यनेन प्रकृते वाक्यलक्षणा निरस्यते इत्यतः प्रकृते एवं स्वीकर्तव्यम्। नाम तत्पुरुषे एव अस्यापि अन्तर्भावः कर्मधारयोपि तत्पुरुषे अन्तर्भवति इति रीत्या अत्र स्वीकृत्य उच्यते। इह च पूर्वपदार्थप्रधाने अर्धपिप्पली इत्यादि तत्पुरुषे उत्तरपदलक्षणया उत्तरपदे लक्षणा स्वीक्रियते। उपकुम्भम् इत्यत्र कुम्भसम्बन्धिनी लक्षणा, अर्धपिप्पली इत्यत्र पिप्पली सम्बन्धिनी लक्षणा। उत्तरपदार्थे लक्षणया समासे शक्तिर्निरस्यते इति भेदात् अपौनरुक्त्यम् इति ध्येयम्। तस्मात् किमस्ति? इत्थञ्च समासे न क्वापि शक्तिः पदशक्त्यैव निर्वाहात् इति वैयाकरणमतं निरस्तम्। वैयाकरणमतं दूषयति इत्थञ्चेति पदशक्त्यैवेति समासघटकीभूतपदशक्तिलक्षणाभ्यामेव। नाम समासघटकीभूतपदेषु पदानां शक्तिलक्षणाभ्याम् एव, शक्त्या वा लक्षणया वा एव सर्वत्रोपपत्तौ पुनः समासे शक्तिर्कल्पना न क्रियते, लक्षणाकल्पना वा न क्रियते। तत्र तदेव उच्यते। अग्रे च तत्र समासेषु समासघटकपदानां शक्त्या लक्षणया वा तत्तद्विशिष्टबोधोपपत्तौ न क्वापि समासे शक्तिः कल्प्यते गौरवादिति समासमात्रे शक्तिः एकदैव निराकरिष्यते इति नानुपपत्तिः। तथा च अन्ततो गत्वा किमस्ति? वैयाकरणानां यद्मतं समासे पुनश्शक्तिस्वीकार्या पृथक्तया पदशक्त्यपेक्षया इति यदुक्तं तदत्र प्रकृते निरस्तं भवति। अनेन किं समासेषु लक्षणाविचारः इति एकः घट्टः परिसमाप्तः। अग्रे इतः प्रभृति आसत्यादीनां निरूपणं भविष्यति, तदग्रे भवति।